आं हृदयाय स्वाहा ओम ह्रीं सरसे स्वाहा ओम हूं शिखागे स्वाहा ओम हैं गवदाय स्वाहा ओम हूं नेत्रेभ्यः स्वाहा ओम सहस्राय स्वाहा मूलेन शिवाय स्वाहा ओम शुक्लांबरधरं विष्णुं सेवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये रामलिंगेश्वर स्वामी कल्याणोत्सवंलो ममोपात समस्त दुर्जके द्वारा श्री परमेश्वराज्ञया परमेश्वर సంకల్పము परमेश्वरी ధారణ ఉంటుంది प्रीत्यर्थं श्री అక్కడి సాంప్రదాయంలోనే संकल्पित प्रकारेण श्री पर्वतवर्धन्यंबिका समेताय रामनाथेश्वर स्वामिनः लोकक्षेमार्थ तिरुकल्याण शुभ उत्साह मंगलकार्येषु यजमान मुखेन मांगल्य पूजां च अध्यकरिष्ये अक्षदान तृतोणस्य मांगल्यम् अस्त्रेण संप्रोक्ष्ये ओम अस्त्राय नमः मांगल्य स्वरूपिणी महालक्ष्म्यासनाय नमः मांगल्य स्वरूपिणी महालक्ष्मी मूर्तये नमः हिरण्यवर्णां हरिणीं सुवर्णरजस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः तां मावः जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामस्वं पुरुषाणः अश्वपूर्वा प्रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमपक्वये श्रीर्मा देवीर्जुषदा कांसोऽस्मितां हिरण्यप्राकारां ज्वलन्ते तृप्तः दर्पगन्ते पद्मे स्थितां पद्मवर्णान्तामिह पक्वये श्रियं चन्द्रां प्रभासागरधा ज्वलन्ति श्रियं लोके देवदुट्टामुदारां तां पद्मिनीं शरणमहं प्रपद्येह लक्ष्मीर्मे नश्यतां त्वावृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नदन्तु मागान्तरागाश्च बाह्याः लक्ष्मीः उभयितुमान् देवसखकीर्तिश्च मुनिना सह प्रादुर्भूतोऽस्मि रात्रेऽस्मिन् कीर्तिवृद्धिं दधातु मे क्षुद्विपासामलां ज्येष्ठामलक्ष्मीर्नाशगाङ्गः अभूतिमसवृद्ध्यं च सर्वान् निर्नुद मे गृहात् गन्धद्वारान्तुराधरिणा नित्यपुट्टाङ्गरीहिणीः ईश्वरीकं सर्वभूतानां तामिह पक्वये श्रियं मनसः काममागोदिं वाचः सत्यमसीमहे पशूनां रूपमन्नस्य मयि श्री श्रियदायजः कर्दमेण प्रजाभूता मयि सम्भव कर्दमा श्रियं वासगमे कुले मातरं पद्ममालिनी आपसृजन्तु स्निग्धानि चिक्लीदवसमे गृहे देवीं मातरग् श्रियं वासगमे कुले आर्द्रां पुष्करिणीं पुट्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यक्कर्णीं मिट्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः मावः जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो धास्यो